दशकं 67 भगवतः त्रिरोदानं पुनः प्रादुर्भावः च स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः आसीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्ष्यः विलीयते सौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिधां तावदजातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापाः समं समेता कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारं हाच्यूतः चम्पककर्णिकार हा मल्लिके मालतिबालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्त्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखिपङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणीचकार त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया वियुक्तां ददृशुश्च राधां ततः समं ता विपिने समन्तात् तमोऽवतारावधिमार्गयन्त्यः पुनर्विमिश्राय मुना तटान्ते वृषं विलेपुश्च जगुर्गुणांस्ते तथा व्यथासङ्कुलमानसानां प्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं किं न चक्रुः प्रमदातिभारात् सत्वं गदात् पालय मारुतेश श्रीकृष्णशरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।